नमामो वयं काननं काननीयं नमामो वयम् पर्वते सागरे वासने भूतले पर्वते सागरे वासने भूतले प्रस्तरे वागते पावनं संगमे प्रस्तरे वागते पावनं संगमे भव्यभूते कृतं संस्मरामो वयं भव्यभूते कृतं संस्मरामो वयं भारतं भारतीयं नमामो वयं वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणी विनायकौ। अत्र अस्माकं महत् सौभाग्यमस्ति यत् उत्तर प्रदेश संस्कृत संस्थान द्वारा ऑनलाइन संस्कृत शिक्षण पाठ्यक्रम निर्माण योजना अंतर्गत प्रेरणा सत्रस्य आयोजनं भवति। इदानीं धनंजय महोदय अस्ति। धनंजय महोदय आमाम् उत्तमम्। तो इदानीं मंच संचालनाय अहं श्री धनंजय महोदय निवेदयामि। महोदयः अद्यतन प्रेरणासत्रस्य मंच संचालनं कुर्यात् इति। श्री धनंजय धनंजय महोदय सन्ते ध्वनि आगच्छति महोदय। आगच्छति महोदय, सम्यक् रूपेण आगच्छति। धनंजय महोदय म्यूट् अस्ति। अधुना श्रूयते ध्वनिः? आगच्छति धनंजय महोदय। आम् अस्तु। मौलौ बर्हजुषे मनोज्ञवपुषे पद्मो लसच्चक्षुषे कालीयाहिरुषे सलीलजनुषे नव्याम्बु आहत्तुषे गोपीतोषकुषे पयोदधिमुषे नीपाग्रमेषेजुषे जिष्णोः सख्यमुपेयुषे प्रणयतः कृष्णाय कंसद्युषे। नमः सर्वसर्वेभ्यः। महतः अस्य प्रमोदस्य अवसरो भवति यत् उत्तरप्रदेश संस्कृत संस्थानेन आयोज्यमानायाम् अस्यां श्रृंखलायाम् अद्य प्रेरणा सत्रे वयं सर्वेपि यत्र समुपस्थिताः स्मः। समेषां भवताम् एकतन्त्रेण स्वागतं वितन्तनीमि। कस्यचिदपि कार्यक्रमस्य शुभारम्भः मंगलाचरणेन भवति इति अस्मदीयानां भारतीयानां काचित् परम्परा। समाप्तिकामो मंगलमाचरेत् इति पंक्तिम् उररीकृत्य कार्यस्य शुभारम्भदृष्ट्या
मंगलाचरणेन शुभारंभः स्यात्। तदर्थम् अहं श्रीमन्तं सत्यप्रकाश मिश्र महोदयम् अनुरुन्धे यत् मंगलाचरणेन कार्यक्रमस्य आरम्भं कुर्वन्तु इति। श्री सत्यप्रकाश महोदय अस्ति वा? हरि ओम्। ॐ गजाननं भूतगणादिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकम् नमामि विघ्नेश्वर पादपङ्कजम्। या कुन्देन्दुतुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। अस्तु, धन्यवादः। हाँ, धनंजय महोदय। अस्तु, ध्वनि श्रूयते न वा? हाँ, ध्वनिः इदानीम् आगच्छति। हाँ, वदतु। एवं, समीचीनं। पुनश्च भगवतीं सरस्वतीं वाग्देवीम् आराधयितुं सरस्वती वन्दनाय अहं सुनीता पाण्डेय महोदयाम् अथ च रेणुका महोदयाम् आह्वयामि। अस्तु गुरुदेव। अहम् आर्यमगढ़ जनपदात् सुनीता पांडे। या कुन्देन्दु तुषारहार धवलाम् या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेत पद्मासना या ब्रह्माच्युत शंकर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। शुक्लां ब्रह्मविचारसारपरमां पाद्यां जगत् व्यापिनी वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिका विदधतीं पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां वन्दे तां परमेश्वरी भगवती बुद्धिप्रदां शारदां वन्दे तां परमेश्वरी भगवती
बुद्धि प्रदान सारिणाम। धन्यवाद। जयतु संस्कृतम जयतु भारतम। हाँ, धनंजय महोदय। धन्यवाद धनंजय महोदय। वंदेतां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। धन्यवादाः भवत्यै। यस्य संस्थानस्य अनुक्रमे उपयुक्ताः संपृक्ताः वयं सर्वेपि संस्कृत शिक्षणे संस्कृत अभ्यासक्रमे संयुक्ताः वर्तन्ते, तस्य संस्थानस्य संस्थान गीतिकां प्रस्तोतुम् अहम् अस्याः एव कक्षायाः छात्रां कविता महोदयाम् आह्वयामि, यत् संस्थान गीतिकां प्रस्तुत्य कार्यक्रमस्य अस्य शोभां वर्धयतु इति। कविता महोदय। श्रुति एक थप्पड़ और दे दीजिए गुरुजी। श्रुति सारी भारी विचारी निज संस्कृति मोहिनी सर्वधेय कवि कुलिकलम ऋषि महापुरुषादिभूषित संस्कृतं जनयति श्रुतं संस्थानिमितजयत् भुवि उत्तरितदेशमद्भुतम् वसुधादिकविकमलीरचनासारिकं गुणिमन्दिरम् भविष्यति पञ्चमवेदभारति भावे भावने च मन्दिरम् कवितायि कलाकलायं दर्शयति कविशंसितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशराजमार्गम् प्रातः कविविकासिकं मृदुकालिका विविधाधिकम् पुरुषार्थपथिसंसर्जितं प्रादेशिकं गुरुदैशिकम् भाषाप्रसारणे मौलिकं बुद्धिभाषितं संस्थानमेतज्जयतु भुवि उत्तरितदेशमद्भुतम् योगिप्रयोगिपुराणिति सूर्यार्तिवैभवरक्षितम् नेत्राणि दृष्टिमेव विमोचितम् साहित्यदर्शनि मूलेशोभिकम् संस्थानमेतज्जयतु भुवि उत्तरिप्रदेशम् अद्भुतम्। जयतु संस्कृत जयतु भारत। धन्यवादाः कविता महोदय। पुनश्च अस्यामेव श्रृङ्खलायां स्वागतगीतार्थम् अत्र कार्यक्रमे ये अतिथयः सम्प्राप्ताः वरीवृत्यन्ते, अस्मदीयानां भारतीयानां परम्परा एवं भूता वर्तते यत् वयं भारतीयाः अतिथि देवं मन्यामहे इति विषयम् उदरीकृत्य
अतिथीनां स्वागतवचोभिः स्वागतगीतेन च स्वागतं स्यात्। तदर्थं स्वागतगानार्थम् अहं संगीता महोदयाम् आह्वयामि। सर्वेभ्यो नमो नमः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मा। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मा। गुरोर्गिर्वाणभाषायां त्वदीयं स्वागतं कुर्मा। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मा। दिनं नो धन्यतं मेतत् इयं मङ्गलमयी बेला। दिनं नो धन्यतं मेतत् इयं मङ्गलमयी बेला। वयं यद् बालिकायेते त्वदीयं स्वागतं कुर्मा। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मा। न काचित् भावना भक्ति न काचित् साधना शक्ति। न काचित् भावना भक्ति न काचित् साधना शक्ति। परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मा। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मा। किमधिकं ब्रूमहे श्रीमन् निवेदन्मे तदेवैक्यम्। किमधिकं ब्रूमहे श्रीमन् निवेदन्मे तदेवैक्यम्। न बाला विस्मृतिं नेया त्वदीयं स्वागतं कुर्मा। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मा। न धूपं दीपो नैवेद्यं न किञ्चित् भक्तिसाहित्यं। न धूपं दीपो नैवेद्यं न किञ्चित् भक्तिसाहित्यं। न पुष्पं चन्दनं श्रीमन् त्वदीयं स्वागतं कुर्मा। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मा। त्वदीयं स्वागतं कुर्मा। त्वदीयं स्वागतं कुर्मा। अस्तु महोदय, धन्यवादः। धन्यवादाः। स्वागतगीतेन स्वागतकृतवत्यै भवत्यै संगीतावर्यायै धन्यवादाः। अधुना स्वागतभाषणाय संस्थानस्य अस्य वृत्तकथनाय अहं सुश्री राधा शर्मा महोदयाम् आकारयामि। परिचयमपि वक्तव्यम्। हरि ओम महोदय वर्तते वा? हरि ओम रंजित महोदयम् रंजित महोदय अतिथिपरिचयं तावत् कार्यताम्। अन्ताधिकां गगने भ्रमन्ति ध्यायेन वीणां परिमादयन्ति कुन्देन्दुकान्तिं
श्वेतवस्त्रयुक्तां सरस्वतीतां मनसा स्मरामि। अतिथीनां परिचयं कारयितुम् अत्यन्तं गौरवम् अनुभवामि। अस्माकम् अस्य कार्यक्रमस्य मुख्यवक्तारः सन्ति मान्यमान्याः कृतधियाः कृतभूरिपरिश्रमाः स्वनामधन्याः संस्कृतसेवकाः संस्कृतमातुः पुत्राः श्रीमन्तः श्री डॉक्टर मोहनलाल महाभागाः। इमे महाभागाः विगतेभ्यः 15 वर्षेभ्यः अहर्निशं संस्कृतमातुः सेवायां संस्कृतभारतीसङ्घटने कार्यं कुर्वन्तः सन्ति। पुनश्च पूर्णकालिकरूपेण अपि महाभागाः वर्षत्रयं दत्तवन्तः सन्ति। पुनः राष्ट्रीयसंस्कृतसंस्थानपक्षतः अनौपचारिक इत्यस्य अपि सञ्चालनं महाभागाः कृतवन्तः सन्ति। अहं चिन्तयामि वर्षत्रयं वा वर्षचतुष्टयं कृतवन्तः सन्ति। पुनश्च आदर्शशिक्षकरूपेण अपि बहुषु वर्गेषु महाभागाः भागं गृहीतवन्तः सन्ति। अधुना महाभागाः सहायकाचार्याः वर्तन्ते केन्द्रीयसंस्कृतविश्वविद्यालये एकलव्यपरिसरे त्रिपुरायाम् अधुना सन्ति। महाभागानाम् अस्मिन् सत्रे हार्दं स्वागतम् अभिनन्दनं वन्दनं च करोमि। नमो नमः। धन्यवादाः। मान्याः अतिथिवर्याः, अहं संस्थानस्य किञ्चित् वृत्तं भवतां पुरस्तात् प्रस्तौतुमीहे। इदम् उत्तरप्रदेशसंस्थानम् उत्तरप्रदेशतः अखिलेपि भारते संस्कृतस्य प्रचाराय प्रसाराय अहर्निशं कार्यं करोति। तथा च न तु उत्तरप्रदेशः अपि तु भारतस्य अन्यान्यपि राज्यानि संस्थानस्य एताभिः योजनाभिः सर्वदा उपकृतानि राज्यानि भवन्ति। उत्तरप्रदेश संस्कृत संस्थानम् इदं संस्कृतदृष्ट्या, संस्कृतसम्भाषणदृष्ट्या, संस्कृतशास्त्रपरम्परादृष्ट्या बहूनि कार्याणि सर्वदा करोत्येव। तथा च अनेन सहैव उत्तरप्रदेश संस्कृत संस्थानं योगस्य, पौरोहित्य कर्मकाण्डस्य, ज्योतिषस्य इत्येतेषां विषयाणामपि शिक्षणम् इदं संस्थानं कुरुते। अस्मात् संस्थानात् बहवः छात्राः इतः प्रशिक्षितो भूत्वा स्वस्वक्षेत्रेषु संस्कृतस्य ध्वजारोहणं कुर्वन्ति। अथ च भारतमेव न, भारतस्य राज्यान्येव न, अपि तु भारतं विहाय अन्ये तथा भूताः बहवः देशाः ये सन्ति, तत्रत्यपि संस्कृतानुरागिणः, संस्कृतछात्राः, संस्कृतप्रेयांशाः जनाः अपि संस्कृतम् अधीत्य स्वस्य जीवनं तावत् लाभान्विताः कुर्वन्तः दरे दृश्यन्ते। इदं संस्थानं अत्र संस्थाने बहवः शिक्षकाः, समन्वयगणाः अपि अस्माभिः सह कार्यं कुर्वन्ति। इदं संस्थानम् अधुना अत्र एका अपरा योजना, यस्यां योजनायां वयं सर्वे युक्ताः स्मः। संस्कृतसम्भाषणस्य एषा योजना, तस्यां योजनायाम् अत्र उपस्थिताः सर्वेपि छात्राः स्वस्य विभिन्नान् कार्यक्रमान् प्रस्तोष्यन्ति। तेषां कार्यक्रमान्, तेषां विषयान् वयं श्रुत्वा, ज्ञात्वा, विचार्य वयं तेषां भाषासौष्ठवमपि तावत् ज्ञास्यामः। समेषां छात्राणां प्रस्तुतेः परम् अहं पुनः अतिथिवर्यान् आकारयामि। ते स्वस्य वचोभिः अस्मान् उरदीकरिष्यन्ते। इदानीं सर्वप्रथमम् अस्यां कार्यक्रमशृङ्खलायां संस्थानगीतिका अस्माभिः श्रुता। अधुना स्वस्य संस्कृतशिक्षणस्य अनुभवं वक्तुम् अहं सुनीता महोदयाम् आकारयामि। सुनीता महोदया कथं किम् अधीते, किम् अधीतवती, किम् इदानीम् अधीयमाना अस्ति, तत्सर्वम् इदानीं स्वस्य अनुभवे वक्ष्यति। सुनीता महोदया। अस्तु महोदय, सर्वेभ्यः नमो नमः। मम नाम सुनीति गुज्जला अस्ति। अहं हिंदी अध्यापिका अस्मि। मम मातृभाषा तेलुगु अस्ति। अहं चेन्नैनगरे निवसामि। मम प्रियभाषा संस्कृतभाषा अस्ति। अहं
संस्कृतभाषाया सम्भाषणं कर्तुं प्रयत्नं करोमि। उत्तरप्रदेश संस्कृत संस्थानस्य ऑनलाइन संस्कृत शिक्षण कक्षा बहु सम्यक् अस्ति। मम प्रशिक्षक डॉक्टर सत्यप्रकाश मिश्र बहु सरलरूपेण अस्मान् पाठयति। तेषां महोदयान् बोधनशैली महं रोचते। शनैः शनैः मम संस्कृत सम्भाषणस्य अभ्यासः अपि भवति। संस्कृतं विश्वस्य प्राचीनतमा भाषा अस्ति। संस्कृतभाषायाः प्रभावः सर्वासां भाषाणाम् उपरि अस्ति। सर्वे निश्चयेन संस्कृतभाषा पठन्तु इति मम निवेदनम् अस्ति। जयतु संस्कृतं, जयतु भारतं। धन्यवादः। धन्यवादः। अस्तु महोदय। धन्यवादाः सुनीति महोदय। गीता सुगीता कर्तव्या इति सूक्तिं मनस्निधाय तावत् गीतापाठं वयं श्रोष्यामः। तत्र गीतापाठं प्रस्तोतुं ललिता मिश्र महोदया आयाति। नमो नमः महोदय। अस्तु महोदय। नमो नमः। सर्वेभ्यो नमो नमः। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्री भगवान् उवाच उदर्मूलमदः शाखं वस्वतं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यः तं वेद स वेदविता। अधः चौद्वं प्रसीता तस्य शाखा गुणप्रवृद्धा विषय प्रवालाद च मूलानि अनुसन्ततानि कर्मानुबन्धनि मनुष्यलोके। न रूपम् अस्य तथा उपलभ्यते नान्तो न चादि न च सम्प्रतिष्ठा। अस्वथम् एनं सुविरूढमूलम् असंसत्रेण देहेन चित्वा। ततः पदं तत्परमार्गितव्यं यस्मिन् गता न निवर्तन्ते तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रभृति प्रसिता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा। द्वन्द्वे विमुक्ता सुखदुःखसञ्जयी गच्छन्ति यमूढा पदम् अव्ययं तत्। न तत् भास्यते सूर्यो न शशाङ्को न पावकः यत् गत्वा न निवर्तन्ते तत् धाम परमं मम। मम एवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रतिष्ठितानि कर्षति। शरीरं यत् अवाप्नोति यच्चापि उत्क्रामति ईश्वरः गृहीत्वा एतानि संयाति वायुगन्धानि वा स्यात्। श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणम् एव च अधिष्ठाय मनः चायं विषयान् उपसेवते। उत्क्रामन्तं स्थितिं वापि भुञ्जानं वा गुणान्वितं विमूढा न अनुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनः चायनं पश्यन्ति आत्मनि अवस्थितं यतन्तापि यत्कृतात्मानः नैनं पश्यन्ति अचेतसः। यथा आदित्यगतं तेज जगत् भास्यते अखिलं यत् चन्द्रमसि यत् चाग्नौ तत्तेजो विद्धि मामकम्। मामकम्। अस्तु महोदय, धन्यवादाः। ललिता महोदय, धन्यवादाः। धन्यवाद महोदय। नमो नमः। धन्यवादाः। धन्यवादाः। इदानीम् अग्रिमे कार्यक्रम प्रस्तुत उपक्रमे अनुभवं स्वस्य अनुभवं पुनश्च तावत् एकम् अनुभवं शृणुमः। अनुभवं वक्तुम् अहं भूमिका अग्रवाल महोदयाम् आह्वयामि। स्वीयम् अनुभवं प्रस्तौतु। भूमिका महोदय अस्ति? आं महोदय। मम ध्वनिः आगच्छति? आयाति आयाति। उच्यताम् महोदय। मम ध्वनिः अस्तु। हाँ, श्रूयते। सर्वेभ्यो नमो नमः। मम नाम भूमिका अग्रवाल अस्ति। अहं संस्कृत विषये स्नातकोत्तर उपाधिं प्राप्तवती, परन्तु पूर्वं मम सामर्थ्यं संस्कृत संभाषणे सम्यक् न आसीत्। अहम् आधुनिक तकनीकी विकास द्वारा तथा उत्तर प्रदेश संस्कृत संस्थानं लखनऊ द्वारा संचालित सतत ऑनलाइन द्वितीय स्तरीय संस्कृत शिक्षण कक्षां स्वीकरोमि। संभाषणे मम गतिः शनैः शनैः वर्धते। अधुना किञ्चित् किञ्चित् संस्कृतं सम्भाषणं करोमि।
माननीय मुख्यमंत्री योगी आदित्यनाथस्य कृपया उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन संस्कृत कक्षाः सर्वत्र प्रतिमासं सञ्चाल्यन्ते। बहवः जनाः संस्कृतम् ऑनलाइन कक्षा माध्यमेन पठन्ति। मम प्रशिक्षकः डॉक्टर सत्यप्रकाश मिश्रः सरलतया अस्मान् पाठयन्ति। संस्थानस्य एतत् शिक्षण कार्यम् अस्ति सराहनीयम्। अहं संस्कृतं किमर्थं पठेयम्? अहं संस्कृत भाषाम् आत्मसन्तुष्टतं भारतीय संस्कृति रक्षार्थं च पठामि। संस्कृत भाषा प्राचीन भाषा वैज्ञानिक भाषा अस्ति। देशे विदेशे च जनाः संस्कृत भाषां पठन्ति। अहं संस्कृते वस्तूनां जानामि। अहं संस्कृत भाषा व्यवहारं किञ्चित् किञ्चित् करोमि। संस्कृत भाषा देववाणी उच्यते। चत्वारः वेदाः योगः वैदिक गणितं ज्योतिषशास्त्रं दर्शनशास्त्रं नाट्यशास्त्रम् आयुर्वेदः इत्यादि संस्कृते एव वर्तन्ते। भारतस्य विकासाय संस्कृते एव विपुल ज्ञान राशिः समुपलभ्यते। विदेशी आक्रान्तारः भारतस्य अपूर्व ज्ञान सम्पदि विनाशाय एव नालन्दा विश्वविद्यालयं विनाशितवन्तः। अधुना संस्कृत भाषायाः अध्ययनेन वयं पुनः भारतं विश्वगुरुं कर्तुं शक्नुमः। अहं संस्थान द्वारा संचालित ऑनलाइन संस्कृत कक्षां पुनः पुनः पठामि। प्रत्येकवारं मम कृते नूतनं ज्ञानं भवति। संस्कृते मम रुचि वर्धते। मम संस्कृत ज्ञाने आत्मविश्वासः वर्धते। संस्कृताय मम जीवनम् अस्ति। जयतु संस्कृतं जयतु भारतम्। धन्यवादाः भूमिका महोदय। अस्मिन्नेव क्रमे भगीरथरथखाता वच्छिन्न जलप्रवाहां प्रवाहिकां या गंगां तावत् स्मरामः। तदर्थं गंगालहरी इति स्तोत्रं तावत् वयं शुश्रूषामः। तदर्थं गंगालहरी श्लोकान् वक्तुमहं विजय महोदयम् आह्वयामि। विजय महोदय गंगालहरीं प्रस्तौतु। महोदयं सादरं नमो नमः। अहम् उत्तराखण्ड प्रदेशस्य अगस्त्यमुनितः वदामि। समृद्धं सौभाग्यं सकलवसुधाया किमपि तन्महेश्वर्यं लीलाजनितजगतः खण्डपरशु श्रुतीनां सर्वस्वं सुकृतमथ मूर्तं सुमनसां सुधा सौन्दर्यं ते सलिलमशिवं न शमयतु दरिद्राणां दैन्यं दोरितमथ दुर्वासनहीनां सुतं दूरी कुर्वन् सकृदोपगतो दृष्टिसरणि अपि द्रागा विद्या द्रुमदलनदीक्षा गुरुरिह प्रवाहस्ते वारां श्रियमयमपारां दिशतु नः वञ्चन्मात् सर्वस्फुटकपट हेरम्बजननी कटाक्ष व्याक्षेपक्षणजनित संक्षोभनिवः भवन्तु त्वं गन्तो हरषियसि गाङ्गा पुनरमि तरङ्गापुतुङ्गा दुरितभरभङ्गाय भजताम् स्मृतिं याता पुंसां कृतसुकृतानामपि च या हरन्त्यन्तस्तं रां तिमिरमिव चन्द्रां सुसरणि यं साते मूर्ति सकलसुरसंसेव्यसलीला नमान्त संतापं त्रिविधमथतापं च हरतं सादरं नमो नमः। धन्यवादाः विजय महोदय।
गंगा गंगेति यो भूयात् योजनानां शतैरपि क्षीयन्ते सर्वपापेभ्यो विष्णुलोकं स गच्छति। इत्येवं प्रकारेण भगवती गंगा भवता स्तुता। गंगालहर्याः इमान् इमान् श्लोकान् श्रुत्वा वयं नितरां धन्याः। अधुना भगवतीं गंगां स्तुत्य तावत् भगवतीं महिषासुरमपि स्तुमः। तदर्थं महिषासुरमर्दनी स्तोत्रं प्रस्तोतुम् अहम् आराध्या गुप्ताम् आह्वयामि। आराध्या अस्ति? जी गुरुजी, अहमस्मि। नमो नमः सर्वेभ्यः। मम नाम आराध्या गुप्ता अस्ति। अहं सप्तमी कक्षायां पठामि। म्यूट अस्ति आराध्या? म्यूट अस्ति, अनम्यूट करोतु। मम नाम आराध्या गुप्ता अस्ति। अद्य अहं भवन्तः सर्वेषां समक्षे श्री महिषासुरमर्दिनी स्तोत्रं गायामि। कृपया मम गुरुजना मम आशीर्वादं ददातु। ऐ गिरिनन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दनुते गिरिवरविन्द्यशिरोधिनिवासिनि विष्णुविलासिनि जिष्णुनुते भगवति हेशिति कण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते सुरवरवर्षिणि दुर्धरधर्षिणि दुर्मुखमर्षिणि हर्षरते त्रिभुवनभूषिणि शङ्करतोषिणि किल्बिषमोषिणि घोषरते धनुजनि रोषिणि दितिसुतरोषिणि दुर्मदशोषिणि सिन्धुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते ऐ जगदम्ब मदम्ब कदम्ब कनप्रियवासिनि हासरते शिखरि शिरोमणि तुंग हिमालय शृंगनिलालय मध्यगते मधु मधुरे मधुकैटभ घञ्जिनि कैटभ भञ्जिनि रासरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते ऐ शतखण्ड विखण्डित रुण्ड विशुण्डित तुण्ड गजाधिपते रिपुगज गण्ड विदारण चण्ड पराक्रम शुण्ड मृगाधिपते निज भुज दण्ड निपादित खण्ड विपादित मुण्ड भटाधिपते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते ऐरणधुर्मदशत्रुविधोदित दुर्धर निर्जर शक्तिमते चतुर विचार धुरीण महाशिव दूतकृत्य प्रमदाधिपते दुहित दुरीह दुराशय दुर्मति दानवदूत कृतान्तमते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते
अयि शरणागत वैरिवधूवर वीरवराभय दायक रे त्रिभुवन मस्तक शूल विरोधि शिरोधि कृतामल शूल करे तुमि धुमि तामर दुंद विनाद महो मुख कृत धिन्नाद करे जय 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 हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। धन्यवादाः आराध्या। बहुत्तमम्। भगवत्याः महिषासुरमर्दन्याः स्तवनेन वयं सर्वेपि आत्मानं नितरां धन्यं मन्यामहे। इदानीं सकालः साम्प्रतम् अस्माकं पुरः समुदितः, यस्य कालस्य प्रतीक्षां वयं कुर्वन्तः आस्म। इदानीं कार्यक्रमस्य अस्य ये मुख्यवक्तारः वर्तन्ते ते सादरं विनिवेद्यन्ते यत् साहित्य रस लवेन अस्मान् साहित्य रसगंगां प्रसार्य अस्मान् आद्रीकुर्वन्तु, आप्लावितान् कुर्वन्तु। तादृशान् साहित्य रसरसिकान् मोहनलाल वर्यान् निवेदयामि यत् स्वीयैः वचोभिः अस्मान् सर्वान् मोहयन्तु इति। मान्याः मोहनवर्याः। धन्यवादाः। नमस्तस्मै गणेशाय यत्कण्ठः पुष्करायते मदाभोगघनध्वानो नीलकण्ठस्य ताण्डवे। ओम श्री गणेशाय नमः। मान्याः अस्य संस्थानस्य कार्यकारी अध्यक्षाः, मान्याः निदेशकाः, अस्याः योजनायाः प्रशिक्षण प्रमुखाः श्रीमान सुधिष्ठवर्याः, वरिष्ठ प्रशासनिक अधिकारी वर्याः मान्याः दिनेश मिश्र वर्याः, अस्याः योजनायाः प्रधान सहायकाः जगदानंद झा महोदयाः, श्री भगवान सिंह वर्याः, प्रशिक्षण समन्वयक श्रीमान धीरज मैथानी महोदयाः, श्रीमान दिव्य रंजन महोदयाः, सुश्री राधा भगिनी एवं अस्य संस्थानस्य मान्याः प्रशिक्षकगणे ये सन्ति ते मान्याः प्रशिक्षकाः। अपि च अस्य कार्यक्रमस्य संचालकाः मान्याः धनंजय महोदयाः। अस्मिन् पटले दृश्यन्ते मान्याः सत्यप्रकाश महोदयाः। अन्य ये केपि समुपस्थिताः सन्ति भ्रातरः भगिन्यश्च अस्याम् इमां सभाम् अहं नमस्करोमि। अनन्तरं स्वकीयं वार्ताम् उपस्थापयामि यथा शक्तिः। अस्याः अस्य सत्रस्य नाम कदाचित् चिन्तयामि प्रेरणासत्रमस्ति इति। यदि अहं सम्यक् अस्मि चेत् धनंजय महोदय वदति प्रेरणासत्रं खलु? एवं प्रेरणासत्रं वर्तते महोदय। अस्तु अस्तु, धन्यवादाः। अहं सौभाग्यवान् अस्मि यत् अत्र पुनः मम उपस्थितिः जाता अस्ति, समाहूतो अस्मि। अहं कदाचित् राष्ट्रीय संस्कृत संस्थानस्य अस्यां योजनायां शिक्षकः आसम् पूर्वं, पुनः अस्मिन् पटले अस्मि इति महदर्शस्य विषयः अयम्। कालः सप्तवादनपर्यन्तम् अस्ति खलु? 8वादनपर्यन्तम्? एवं अष्टवादने समाप्यते। अस्तु। तो अहं चिन्तयामि यत् एकं लघुं
लघु प्रसंगं समुपस्थापयामि, अनन्तरं स्वकीयां वार्तां समापयामि। अहं चिन्तयामि अत्र ये कार्यकर्तारः सन्ति तान् सर्वान् किञ्चित् तत् प्रेरणास्तोत्रमस्ति चेत् एकं प्रेरक प्रसंगं स्थापयामि। कदाचित् अत्र ये केऽपि नूतन प्रप्रथमं समागताः स्युः, प्रप्रथमं प्रशिक्षणं प्राप्तवन्तः स्युः, तादृशाः अपि संस्कृत इच्छुकाः स्युः। अहं तानेव उद्दिश्य किञ्चित् वदामि। यत्र एकं प्रसंगं श्रावयामि, तावत् तेन माध्यमेनैव अग्रे गच्छामः। राजा दिलीप आसीत्। राजा दिलीप किमपि इष्टवान्, तस्य हृदये कापि इच्छा आसीत् किमपि प्राप्तुं। बहु चिन्तितः आसीत् तां प्राप्तुं। सः वसिष्ठ मुनेः आश्रमं प्रति गतवान्। यथा अस्माकमपि इच्छा भवति यत् संस्कृतं प्राप्नुमः, संस्कृतं कथम् आगच्छेत्, संस्कृतं कथं वदिष्यामः इति विचिन्त्य कमपि आश्रयम् अन्वेषणं कुर्मः। अन्वेषणे सति किमपि प्राप्यते। यथा अस्माभिः राष्ट्रीय संस्कृत संस्थान इति उत्तर प्रदेश संस्कृत संस्थानं प्राप्तं, तथैव राजा दिलीप अपि वसिष्ठं प्रति प्राप्तवान्। तं गुरुं सः इष्टवान्। स्वकीयां मानसिकी या इच्छा आसीत् तां श्रावितवान्। यत् मम इच्छा अस्ति यत् अहं पुत्रवान् भवेमिति। तु यथा अस्माकमपि इच्छा भवति यत् संस्कृत ज्ञातारः कथं भवामः, कथं संस्कृतं वदामः इति विचिन्त्य कमपि गुरोः पार्श्वे गच्छामः। वयं गुरुं प्राप्तवन्तः अपि स्याम इति चिन्तयामि। कः गुरुः इति भवन्तः सर्वे जानन्ति। यत् मम गुरु कः, कस्य पार्श्वे संस्कृतं प्राप्तुं वयम् अधुना समागताः स्मः। यदा साक्षात् दिलीपः यदा गतवान् वसिष्ठस्य पार्श्वे यत् अहं पुत्रं प्राप्तुम् इच्छामि, तदानीं तस्य गुरुः दिलीप वसिष्ठ मुनि वदति, अस्तु यदा एवम् इच्छा अस्ति चेत् एकं कार्यं कुर्वन्तु। एषा मम धेनुः अस्ति नन्दिनी, नन्दिन्याः सेवां कुर्वन्तु, इच्छापूर्तिः भविष्यति। तदा राजा दिलीपः नन्दिन्याः सेवायां रतः अभवत्। न पृष्टवान् एतस्याः सेवया कथं पुत्रप्राप्तिः भवेत् इति। अस्मासु केचन तथा चिन्तयन्तः स्युः यत् मुखे संस्कृतम् आगच्छेत्, तन्निमित्तं तु वयं सर्वे प्रशिक्षणं प्राप्तवन्तः। केचन प्रयत्नरता अपि सन्ति, संस्कृतं मुखे अस्ति इति महत् हर्षस्य विषयः। तथापि केचन अत्र तथा स्युः यत् मम मुखे संस्कृतं तु अस्ति एव नहि, कथम् आगच्छेत्, अहं तु प्रशिक्षणं प्राप्तवान् गुरोः पार्श्वे तर्हि तो गुरु पाठितवान्, मार्गं दर्शितवान्, कुत्र गन्तव्यं, कथं गन्तव्यम् इति अहं चिन्तयामि। राजा दिलीपः नन्दिन्या या नन्दिनी तस्याः निप्रश्न युक्त भूत्वा तस्याः सेवाम् अकरोत्। कालान्तरे राजा दिलीपस्य तस्याः पत्न्याः सुदक्षिणायाश्च परीक्षा जाता, नन्दिन्याः कृता परीक्षा।
तस्यां परीक्षायां राजा दिलीपः उत्तीर्णः। नन्दिनी प्रसन्ना अभवत्। अनन्तरं पुत्रप्राप्तेः आशीर्वादं प्राप्तवान्। अनन्तरं राजा दिलीपस्य पुत्रः रघुः प्राप्तः। इत्युक्ते कामनां प्राप्तुं मनोकामना पूर्तिः भवेत्, तन्निमित्तं परिश्रमः अपेक्षितः भवति। अस्माकमपि मनोकामना अस्ति, किञ्चित् कापि मनोकामना अस्ति। का अस्ति? अहं चिन्तयामि मम मुखे अपि संस्कृतं भवेत्, अहमपि संस्कृतं वदेयम् इति। तो एतत् कथं पूर्तिः भवेत्? तन्निमित्तं आवश्यकमस्ति यत् अस्माभिः सर्वदा संस्कृतविषये चिन्तनं करणीयमस्ति। समाजे संस्कृतस्य कार्यं करणीयमस्ति। अत्र ये केऽपि प्रप्रथमं सम्प्राप्ताः सन्ति, प्रप्रथमं संस्थानं प्रति समागताः सन्ति, प्रप्रथमं संस्कृत प्रशिक्षणं प्राप्य वदन्तः सन्ति मुखे संस्कृतमस्ति। मम निवेदनमस्ति यत् अस्माभिः समाजे कार्यं करणीयं। यदि समाजे कार्यं कुर्मः चेत् कदाचित् मुखे संस्कृतम् अवश्यमेव आगच्छेत्। यदि कार्यं न भवति, संस्कृतस्य कार्यं न भवति, तर्हि कदाचित् समस्या भवेत्। प्रशिक्षणं प्राप्य एतत् सर्वं यदि कार्यं न कुर्मः, संस्कृतं वारं वारं न वदामः, संस्कृतं यदि न शृणुमः, संस्कृतस्य विषये न चिन्तनं कुर्मः चेत् कदाचित् यद् अधुना श्रोतुं क्षमता आगता अस्ति, अधुना किञ्चित् वक्तुं क्षमता आगता अस्ति, कदाचित् मातृभाषया यदि वदिष्यामः चेत् तस्याः कदाचित् हानिः भवेत्। यदि संस्कृतं प्रति नियोजनं मनसः नास्ति चेत् कदाचित् हानिः भवेत्। यथा राजा दिलीपः कदापि चिन्तनं न कृतवान्, कदापि प्रश्नं न कृतवान् यत् नन्दिन्याः सेवया कथं पुत्रप्राप्तिः भवेत् इति। तथैव अहं चिन्तयामि ये केऽपि अत्र संयुक्ताः समाजे कथं संस्कृतछात्राः अग्रे आगच्छेयुः, संस्कृतेतर छात्राः संस्कृतं प्रति आगच्छेयुः। तन्निमित्तं यत्र अहम् अस्मि न्यूनातिन्यून 10 जनाः 20 जनाः वा अस्माकम् एकः समूहः भवेत्, संस्कृतसमूहः भवेत् इति अस्माभिः एकैकै अपि चिन्तनीयं भवति। यदि एवं चिन्तनं कुर्मः चेत् अस्माकं पार्श्वे संस्कृतेतर छात्राः ये आगमिष्यन्ति, संस्कृतेतर ये मित्राणि सन्ति ते आगच्छन्ति चेत् अवश्यमेव संस्कृतभाषा मम मुखे अपि भविष्यति, मम मित्रस्य अपि मुखे भविष्यति, अनन्तरं समाजे अपि संस्कृतं भविष्यति। अनन्तरं संस्कृतभाषा अहं चिन्तयामि यत् यथा देवानां भाषा अधुना उच्यते, संस्कृतभाषा देवभाषा, देवभाषा संस्कृतम् इति वयं वदामः। तो हर्षस्य विषयः यत् वयं सर्वे संस्कृतेन उदित्वा किञ्चित् देवानाम् अंशं प्राप्नुमः इति मम आशा। तो देवकार्यं कुर्मः वयं यदि संस्कृतकार्यं कुर्मः चेत् समाजे बहुविधकार्याणि चलन्ति। अस्माकं कार्यं संस्कृतकार्यं, संस्कृतजनानां सङ्गठनकार्यं। यदि सङ्गठनं कुर्मः चेत् अवश्यमेव अस्माकं मनोकामना पूर्तिः भवेत् इति चिन्तयामि। संस्कृतं अस्माकं मातृभाषा भवेत्, समाजे शिशूनां मातृभाषा भवेत्। अस्माकं प्रिया भाषा तु अस्ति एव, अग्रे अपि एतस्याः प्रसारः भवतु। संस्कृतेतर ये छात्राः सन्ति, संस्कृतेतर ये कार्यं कुर्वन्तः सन्ति, कथं संस्कृतं प्रति तेषां रुचिः वर्धतु इति वयं चिन्तयामः, इति एतस्य विस्तारं कुर्मः इति अहं चिन्तयामि। मम भावना एषा। यदि मम मनोकामना अस्ति तस्याः पूर्तिं कर्तुं अवश्यमेव परिश्रमः
अपेक्षितः भवति, कालः समयः अपि अपेक्षते। बहु तत्र उद्वेगः न करणीयः। यत् अहं संस्कृतं न जानामि, संस्कृतं कथं वदामि, संस्कृतस्य प्रशिक्षणं प्राप्तवान् तथापि न वदामि, कथं मुखे आगच्छतु, अत्र उद्वेगः न करणीयः। मात्र संस्कृतं चिन्तनं, संस्कृत संगठनं, संस्कृत मित्रं, संस्कृत समूहः, एतत् सर्वं यदि मम मनसि भवति चेत् अवश्यमेव अहमपि संस्कृतं वक्तुं समर्थः भविष्यामि इति धिया संस्कृत कार्यं यदि भवद्भिः क्रियते चेत् अवश्यमेव मुखे संस्कृतं भविष्यति इति अहं मन्ये। अपि च अग्रे अहं कार्तज्ञं ज्ञापयामि यत् मम कृते एतस्मिन् सत्रे अस्य कार्यक्रमस्य संयोजकाः समयं दत्तवन्तः मम कृते। आभारं कार्तज्ञं विज्ञाप्य अहं धन्यवाद पुरस्सर विरमामि। विस्तरात् धन्यवादः। धन्यवादः मोहन महोदय। भवतां वचनेन स्मित मुखेन स्मित वचनेन साहित्यरस परिपूर्णेन वचनेन प्रेरिताः वयं सर्वेपि आत्मानं धन्यं मन्यामहे। अधुना कार्यक्रमे धन्यवादः महोदय, स्वागतम्। कार्यक्रमस्य उपस्थितानां कार्यक्रमे अस्मिन् उपस्थितानां समेषाम् एकतन्त्रेण धन्यवादं तावत् वक्तुम् अहं श्रीमन्तं लक्ष्मीकान्त महोदयं प्रार्थये यत् कार्यक्रमे उपस्थितानां समेषाम् एकतन्त्रेण धन्यवादं करोतु इति। धन्यवादः। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां संजीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांस्तहस्तचरणश्रवणात्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। सर्वेभ्यः नमो नमः। उत्तरप्रदेश ऑनलाइन प्रशिक्षण संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन बौद्धिक सत्रं समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमेऽस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनम्। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वान् अस्मन् मध्ये समागताः सन्ति। तावदहं समागतेभ्यः अस्माकं मार्गनिर्देशनं कृतवद्भ्यः अतिथिचरणेभ्यः केन्द्रीय संस्कृत विश्वविद्यालय त्रिपुरातः समागतेभ्यः डॉक्टर मोहनलाल वर्मा महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः श्रीमान विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः योजना प्रमुखः श्रीमान भगवान सिंह महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुदिष्ट कुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने कक्षा प्रबंधने प्रशिक्षक प्रबंधने च निरंतरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्रीमान धीरज मैठाणी महोदयेभ्यः श्री दिव्यरंजन महोदयेभ्यः सुश्री राधा शर्मा महोदयाभ्यः धन्यवादं विज्ञापयामि। सत्रस्य संचालने सहकृतवद्भ्यः पूजा वाजपेयी महोदयाभ्यः डॉक्टर सत्यप्रकाश मिश्र महोदयेभ्यः रंजीत तिवारी महाभागेभ्यः डॉक्टर जीवन प्रकाश तिवारी महोदयेभ्यः श्रीमान धनंजय मिश्र महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणं गीतिका प्रतिभा प्रदर्शनम् इति एतेषु भागं ग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। जयतु संस्कृतं जयतु भारतम्। सर्वेषां धन्यवादं कृतवद्भ्यः भवद्भ्यः अपि धन्यवादं ज्ञापयामि।
वस्तुतः लक्ष्मीकान्ताय धन्यवाद ज्ञापनस्य अस्माकं सामर्थ्यं नास्ति, तथापि वाचा भवती अपि धन्यवादं व्याहरामि। पुनश्च कार्यक्रमः अत्रैव इदानीं शान्तिमन्त्रेण उपशाम्यति। तदर्थं शान्तिमन्त्रार्थमहं रेखा तिवारी महोदयाम् आह्वयामि। रेखा तिवारी महोदया। सर्वेभ्यो नमो नमः। गुरुजना। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरम कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा, छल छल कल कल प्रवहतु दिश दिश पावन संस्कृति धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। धन्यवादः। सर्वेभ्यो नमो नमः। धन्यवादाः। अधुना कार्यक्रमः अत्रैव सम्पद्यते।